ॐ श्री गणेशाय नमः। अथ श्री गणेशाष्टकम्। लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते। वन्दे श्रीजगदम्बिकां सरस्वतीं वन्दे जगद्व्यापिनीं वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम्। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सिद्धिदं तं गणेशं नमामि। प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सिद्धिदं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सिद्धिदं तं गणेशं नमामि। सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सिद्धिदं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवाः तथा प्रार्थयन्तश्च वेदाः गणेशं गणेशाश्रये सन्ति जीवाः समस्ताः प्रभुं सिद्धिदं तं गणेशं नमामि। प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सिद्धिदं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सिद्धिदं तं गणेशं नमामि। प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत्। लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते। वन्दे श्रीजगदम्बिकां सरस्वतीं वन्दे जगद्व्यापिनीं वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम्। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सिद्धिदं तं गणेशं नमामि। प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यं
नित्यमानन्दकन्दं निरीहं प्रभुं सेद्यदं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सेद्यदं तं गणेशं नमामि। सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सेद्यदं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवाः तथा प्रार्थयन्तश्च वेदाः गणेशं गणेशाश्रये सन्ति जीवाः समस्ताः प्रभुं सेद्यदं तं गणेशं नमामि। प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्यदं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्यदं तं गणेशं नमामि। प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत्। लम्बोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते। वन्दे श्रीजगदम्बिकां सरस्वतीं वन्दे जगद्व्यापिनीं वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम्। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सेद्यदं तं गणेशं नमामि। प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्यदं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सेद्यदं तं गणेशं नमामि। सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सेद्यदं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवाः तथा प्रार्थयन्तश्च वेदाः गणेशं गणेशाश्रये सन्ति जीवाः समस्ताः प्रभुं सेद्यदं तं गणेशं नमामि।
प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सिद्धिदं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश, प्रसन्नो भवन् सर्वदा बुद्धिनाथ। परं दर्शनं मां ददातु यनन्त, प्रभुं सिद्धिदं तं गणेशं नमामि। प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत्। लम्बोदराय शिवपुत्र गणेश्वराय, बुद्धिप्रदाय भवदुःखविनाशकाय, त्रैलोक्यपूज्य परमाद्भुतकारणाय, विघ्नान्तकाय सुखदाय नमो नमस्ते। वन्दे श्रीजगदम्बिकां सरस्वतीं, वन्दे जगद्व्यापिनीं, वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां, वन्दे ब्रह्मस्वरूपिणीं च विमलां, वन्दे जगन्मातरं, वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम्। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं, जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सिद्धिदं तं गणेशं नमामि। प्रसन्नं सदा ब्रह्मरूपं तुरीयं, सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सिद्धिदं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं, सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सिद्धिदं तं गणेशं नमामि। सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं, सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सिद्धिदं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं, सुज्ञानं सुखं सत्स्वरूपं सुगम्यं, सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवाः, तथा प्रार्थयन्तश्च वेदाः गणेशं। गणेशाश्रये सन्ति जीवाः समस्ताः, प्रभुं सिद्धिदं तं गणेशं नमामि। प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सिद्धिदं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश, प्रसन्नो भवन् सर्वदा बुद्धिनाथ। परं दर्शनं मां ददातु यनन्त, प्रभुं सिद्धिदं तं गणेशं नमामि। प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत्। लम्बोदराय शिवपुत्र गणेश्वराय, बुद्धिप्रदाय भवदुःखविनाशकाय, त्रैलोक्यपूज्य परमाद्भुतकारणाय, विघ्नान्तकाय सुखदाय नमो नमस्ते। वन्दे श्रीजगदम्बिकां सरस्वतीं, वन्दे जगद्व्यापिनीं, वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां,
वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम् अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सिद्धिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सिद्धिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सिद्धिदं तं गणेशं नमामि सदूर्वादलं कुम्कुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सिद्धिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवाः तथा प्रार्थयन्तश्च वेदाः गणेशं गणेशाश्रये सन्ति जीवाः समस्ताः प्रभुं सिद्धिदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सिद्धिदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सिद्धिदं तं गणेशं नमामि प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत् लम्बोदराय शिवपुत्रगणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते वन्दे श्रीजगदम्बिकां सरस्वतीं वन्दे जगद्व्यापिनीं वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम् अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सिद्धिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सिद्धिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सिद्धिदं तं गणेशं नमामि सदूर्वादलं कुम्कुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं
प्रभुं सेद्यदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवाः तथा प्रार्थयन्तश्च वेदाः गणेशं गणेशास्त्रये सन्ति जीवाः समस्ताः प्रभुं सेद्यदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्यदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्यदं तं गणेशं नमामि प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत् लम्बोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते वन्दे श्रीजगदम्बिकां सरस्वतीं वन्दे जगद्व्यापिनीं वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम् अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सेद्यदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्यदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सेद्यदं तं गणेशं नमामि सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सेद्यदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवाः तथा प्रार्थयन्तश्च वेदाः गणेशं गणेशास्त्रये सन्ति जीवाः समस्ताः प्रभुं सेद्यदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्यदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्यदं तं गणेशं नमामि प्रातःकाले शुचिर्भूत्वा
ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रम् सुखदं मोक्षदं भवेत्। लम्बोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते। वन्दे श्रीजगदम्बिकां सरस्वतीं वन्दे जगद्व्यापिनीं वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम्। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सेद्यं तं गणेशं नमामि। प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्यं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सेद्यं तं गणेशं नमामि। सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सेद्यं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवाः तथा प्रार्थयन्तश्च वेदाः गणेशं गणेशाश्रये सन्ति जीवाः समस्ताः प्रभुं सेद्यं तं गणेशं नमामि। प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्यं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्यं तं गणेशं नमामि। प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रम् सुखदं मोक्षदं भवेत्। लम्बोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते। वन्दे श्रीजगदम्बिकां सरस्वतीं वन्दे जगद्व्यापिनीं वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम्। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सेद्यं तं गणेशं नमामि। प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यं
नित्यमानन्दकन्दं निरीहं प्रभुं सेद्यदं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सेद्यदं तं गणेशं नमामि। सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सेद्यदं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवाः तथा प्रार्थयन्तश्च वेदाः गणेशं गणेशाश्रये सन्ति जीवाः समस्ताः प्रभुं सेद्यदं तं गणेशं नमामि। प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्यदं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्यदं तं गणेशं नमामि। प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत्। लम्बोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते। वन्दे श्रीजगदम्बिकां सरस्वतीं वन्दे जगद्व्यापिनीं वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम्। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सेद्यदं तं गणेशं नमामि। प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्यदं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सेद्यदं तं गणेशं नमामि। सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सेद्यदं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवाः तथा प्रार्थयन्तश्च वेदाः गणेशं गणेशाश्रये सन्ति जीवाः समस्ताः प्रभुं सेद्यदं तं गणेशं नमामि।
प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सिद्धिदं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश, प्रसन्नो भवन् सर्वदा बुद्धिनाथ। परं दर्शनं मां ददातु यनन्त, प्रभुं सिद्धिदं तं गणेशं नमामि। प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रम् सुखदं मोक्षदं भवेत्। लम्बोदराय शिवपुत्र गणेश्वराय, बुद्धिप्रदाय भवदुःखविनाशकाय, त्रैलोक्यपूज्य परमाद्भुतकारणाय, विघ्नान्तकाय सुखदाय नमो नमस्ते। वन्दे श्रीजगदम्बिकां सरस्वतीं, वन्दे जगद्व्यापिनीं, वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां, वन्दे ब्रह्मस्वरूपिणीं च विमलां, वन्दे जगन्मातरं, वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम्। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सिद्धिदं तं गणेशं नमामि। प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सिद्धिदं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सिद्धिदं तं गणेशं नमामि। सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सिद्धिदं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवाः तथा प्रार्थयन्तश्च वेदाः गणेशं गणेशास्त्रगे सन्ति जीवाः समस्ताः प्रभुं सिद्धिदं तं गणेशं नमामि। प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सिद्धिदं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश, प्रसन्नो भवन् सर्वदा बुद्धिनाथ। परं दर्शनं मां ददातु यनन्त, प्रभुं सिद्धिदं तं गणेशं नमामि। प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रम् सुखदं मोक्षदं भवेत्। लम्बोदराय शिवपुत्र गणेश्वराय, बुद्धिप्रदाय भवदुःखविनाशकाय, त्रैलोक्यपूज्य परमाद्भुतकारणाय, विघ्नान्तकाय सुखदाय नमो नमस्ते। वन्दे श्रीजगदम्बिकां सरस्वतीं, वन्दे जगद्व्यापिनीं, वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां,
वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम् अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सिद्धिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सिद्धिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सिद्धिदं तं गणेशं नमामि सदूर्वादलं कुम्कुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सिद्धिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवाः तथा प्रार्थयन्तश्च वेदाः गणेशं गणेशाश्रये सन्ति जीवाः समस्ताः प्रभुं सिद्धिदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सिद्धिदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सिद्धिदं तं गणेशं नमामि प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत् लम्बोदराय शिवपुत्रगणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते वन्दे श्रीजगदम्बिकां सरस्वतीं वन्दे जगद्व्यापिनीं वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम् अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सिद्धिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सिद्धिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सिद्धिदं तं गणेशं नमामि
सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सेद्यं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवाः तथा प्रार्थयन्तश्च वेदाः गणेशं गणेशास्त्रये सन्ति जीवाः समस्ताः प्रभुं सेद्यं तं गणेशं नमामि। प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्यं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्यं तं गणेशं नमामि। प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत्। लम्बोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते। वन्दे श्रीजगदम्बिकां सरस्वतीं वन्दे जगद्व्यापिनीं वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम्। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सेद्यं तं गणेशं नमामि। प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्यं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सेद्यं तं गणेशं नमामि। सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सेद्यं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवाः तथा प्रार्थयन्तश्च वेदाः गणेशं गणेशास्त्रये सन्ति जीवाः समस्ताः प्रभुं सेद्यं तं गणेशं नमामि। प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्यं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ
परं दर्शनं मां ददातु यनन्त प्रभुं सेद्यं तं गणेशं नमामि। प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत्। लम्बोदराय शिवपुत्रगणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते। वन्दे श्रीजगदम्बिकां सरस्वतीं वन्दे जगद्व्यापिनीं वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम्। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सेद्यं तं गणेशं नमामि। प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्यं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सेद्यं तं गणेशं नमामि। सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सेद्यं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवाः तथा प्रार्थयन्तश्च वेदाः गणेशं गणेशास्त्रये सन्ति जीवाः समस्ताः प्रभुं सेद्यं तं गणेशं नमामि। प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्यं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्यं तं गणेशं नमामि। प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत्। लम्बोदराय शिवपुत्रगणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते। वन्दे श्रीजगदम्बिकां सरस्वतीं वन्दे जगद्व्यापिनीं वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम्। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं
प्रभुं सेद्यदं तं गणेशं नमामि। प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्यदं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सेद्यदं तं गणेशं नमामि। सदूर्वादलं कुम्कुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सेद्यदं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवाः तथा प्रार्थयन्तश्च वेदाः गणेशं गणेशाश्रये सन्ति जीवाः समस्ताः प्रभुं सेद्यदं तं गणेशं नमामि। प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्यदं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्यदं तं गणेशं नमामि। प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत्। लम्बोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते। वन्दे श्रीजगदम्बिकां सरस्वतीं वन्दे जगद्व्यापिनीं वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकां वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम्। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्द्यं पवित्रं प्रभुं सेद्यदं तं गणेशं नमामि। प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्यदं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सेद्यदं तं गणेशं नमामि। सदूर्वादलं कुम्कुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सेद्यदं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवाः
तथा प्रार्थयन्तश्च वेदः गणेशं गणेशास्त्रये सन्ति जीवः समस्तः प्रभुं सेद्यदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्यदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्यदं तं गणेशं नमामि प्रातःकाले शुचिर्भूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत्।